कामाक्षी अष्टकम् श्रीकाञ्चीपुरवासिनीं भगवतीं श्रीचक्रमध्ये स्थितां कल्याणीं कमनीयचारुमकुटां कौसुम्बवक्त्रान्वितां श्रीवाणी शचिपूजिताङ्घ्रियुगलां चारुस्मितां सुप्रभां कामाक्षीं करुणामयीं भगवतीं वन्दे परां देवतां मालोमौक्तिककन्धरां शशिमुखीं शम्भुप्रियां सुन्दरीं शर्वाणीं शरचापमण्डितकरां शीतांशु बिम्बाननां वीणागानविनोद केलिरसिकां विद्युत्प्रभाभासुरां कामाक्षीं करुणामयीं भगवतीं वन्दे परां देवतां श्यामां चारुनितम्बिनीं गुरुभुजां चन्द्रवतंसां शिवां शर्वालिङ्गितनीलचारुवपुषीं शान्तां प्रबालाधरां बालां बालतमालकान्ति रुचिरां बालार्कबिम्बोज्ज्वलां कामाक्षीं करुणामयीं भगवतीं वन्दे परां देवतां लीलाकल्पितजीवकोटिनिवहां चिन्द्रपिणीं शङ्करीं ब्रह्माणीं भवरोगतापशमनीं भव्यात्मिकां शाश्वतीं देवीं माधवसोदरीं शुभकरीं पञ्चाक्षरीं पावनीं कामाक्षीं करुणामयीं भगवतीं वन्दे परां देवतां वामां वारिजलोचनां हरिहरब्रह्मेन्द्रसम्पूजितां कारुण्यामृतवर्षिणीं गुणमयीं कात्यायनीं चिन्मयीं देवीं शुम्भनिषूदिनीं भगवतीं कामेश्वरीं देवता कामाक्षीं करुणामयीं भगवतीं वन्दे परां देवतां कान्तां काञ्चनरत्नभूषितगलां सौभाग्यमुक्तिप्रदां कौमारीं त्रिपुरान्तकप्रणयिनीं कादम्बनीं चण्डिकां देवीं शङ्करयत्सरोजनिलयां सर्वादहन्त्रीं शुभां कामाक्षीं करुणामयीं भगवतीं वन्दे परां देवतां शान्तां चञ्चलचारुनेत्रयुगलां शैलेन्द्रकन्यां शिवां वाराहीं धनुजान्तकी त्रिनयनीं सर्वात्मिकां माधवीं सौम्यां सिन्धुसुतां सरोजवदनां वाग्देवतामम्बिकां कामाक्षीं करुणामयीं भगवतीं वन्दे परां देवतां चन्द्रार्कानलोचनां गुरुकुचां सौन्दर्यचन्द्रोदयां विद्यां विन्ध्यनिवासिनीं पुरहरप्राणप्रियां सुन्दरीं मुग्धस्मेरसमीक्षणेन सततं सम्मोहयन्तीं शिवा कामाक्षीं करुणामयीं भगवतीं वन्दे परां देवताम्।